अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। साम्प्रतं प्रमुखाः वार्ताः। गृहमन्त्रिणः अमितशाहस्य पश्चिमबङ्गालयात्रा अद्य। राज्ये नवप्रशासनस्य सङ्घटनात् प्राक् करिष्यति महत्त्वपूर्णानि उपवेशनानि। सम्भावितमन्त्रिमण्डलस्य सङ्घटनमभिलक्ष्य अपि सम्भवेत् अत्र चर्चा। तमिलनाडुराज्ये नवप्रशासनस्य सङ्घटनमभिलक्ष्य सन्देहः यथावस्थः। राजनीतिकपरायाः अनिश्चिततायाः मध्ये बहुमतसङ्कलने सन्नद्धं टीवीके इत्येतत् दलं। तावत् विजयः पुनः मिलितवान् राज्यपालम्। विदेशमन्त्रिणः डॉक्टर एस जयशङ्करस्य सूरीनाम त्रिनिदाद टोबैगो यात्राक्रमः प्रवर्तमानः। सूरीनाम देशस्य नेशनल असेंबली इत्येतत् पदस्य अध्यक्षं मिलितवान् असौ। अनेकेषु महत्त्वपूर्णेषु प्रकरणेषु समाचरिता चर्चा। ईरान देशेन संयुक्तराज्य अमेरिका देशमालक्ष्य युद्धविरामोल्लङ्घनपरः आरोपः प्रकाशितः। संयुक्तराज्य अमेरिका देशस्य सेनया कथितं होर्मुज़ स्ट्रेट् इत्यत्र संयुक्तराज्य अमेरिकायाः डिस्ट्रॉयर इत्येतस्मिन् आक्रमणस्य प्रत्युत्तरे कृतं गतं कार्याचरणम्। रूस यूक्रेन मध्ये द्विदिनात्मकः युद्धविरामः प्रवर्तितः। विक्ट्री डे इत्येतस्मै समारोहाय रूस देशेन कृता आसीत् घोषणा। रूस देशेन कथितं संघर्षविरामोल्लङ्घनं भविष्यति चेत् उचितं प्रत्युत्तरं प्रदास्यते। क्रीडावार्तायां तीरन्दाजी विश्वकप इत्येतस्यां लक्ष्यवेधप्रतियोगितायां भारतीय महिला क्रीडकानाम् अद्भुतं प्रदर्शनम्। 10 वारं प्रतियोगितां विजितवत् कोरियादलं पराजित्य प्रतियोगितायाः निर्णायके चक्रे भारतेन प्राप्तं स्थानं। तावत् स्वर्णपदकार्जनस्पर्धायां चीन देशेन समं भविष्यति साम्मुख्यम्। साम्प्रतं वार्ताः विस्तरेण। केन्द्रीय गृहमन्त्री अमितशाहः दिनद्वयार्थं पश्चिमबङ्गालप्रवासे अस्ति। अत्रान्तरे असौ संघस्य भाजपादलस्य च प्रमुखैः सह विशेषोपवेशनानि समाचरेत्। राज्ये अनतिचिरम् एव सम्पन्नेषु निर्वाचनेषु भाजपादलस्य महाविजयस्य अनन्तरं गृहमन्त्रिणः एषः प्रवासः अतिविशिष्टः कथ्यमानः अस्ति। तत्र गृहमन्त्री राज्यप्रवर्तिनः भाजपादलस्य प्रमुखगणेन सह उपवेशनं विधाय सङ्घटनदृशा नूतनरणनीतिकदृशा च चर्चाः कुर्यात्। कथ्यमानमस्ति यत् प्रशासनसङ्घटनस्य अथ सम्भावितमन्त्रिमण्डलस्य अपि चर्चा अत्रैव जायेत। अद्यैव अपराह्णे अमितशाहः विश्व बाङ्ग्ला कन्वेन्शन सेण्टर् इत्यत्र सम्प्राप्य भाजपाविधायकैः सह महत्त्वपूर्णम् उपवेशनं कुर्यात्। श्वः च असौ कोलकातायाः ब्रिगेड् परेड् ग्राउण्ड् इत्यत्र रवीन्द्रजयन्त्यवसरे नवनिर्वाचितस्य भाजपा प्रशासनस्य शपथग्रहणसमारोहे अपि सम्मिलितः भविष्यति। तत्रैव पश्चिमबङ्गालराज्ये राज्यपालः आर्.एन्. रविः संविधाने प्रदत्तानां शक्तीनां प्रयोगपुरस्सरं पश्चिमबङ्गालविधानसभायाः निरस्तीकरणाय आदेशं प्रदत्तवान्। एषः आदेशः गतदिनात् प्रवर्तमानः अस्ति। कोलकाता प्राशासनिकपत्रद्वारा प्रकाशितायाः असाधारणाधिसूचनायाः अनुसारम् एषा अधिसूचना संसदीयकार्यविभागेन पश्चिमबङ्गालप्रशासनेन प्रकाशिता अस्ति। अवधेयं यत् विधानसभायाः निरस्तीकरणपरः औपचारिकः एषः आदेशः नवप्रशासनस्य सङ्घटनपरायाः प्रक्रियायाः एकः अनिवार्यः भागः अस्ति। सद्यः सम्पन्नस्य विधानसभा निर्वाचनस्य अनन्तरं मुख्यमन्त्रिपदासीना ममता बैनर्जी इत्येषा स्वपदात् त्यागपत्रं नैव प्रदत्तवती। तावत् राज्यपालस्य उक्तस्य आदेशस्य अनन्तरं साम्प्रतं पुरातनविधानसभायाः निरस्तीकरणेन सहैव नवनिर्वाचितस्य प्रशासनस्य शपथग्रहणसमारोहः समायोजयिष्यते।
गतदिने देशेन सिन्दूराभियानस्य प्रथमा वर्षपूर्तिः समाचरिता। विगते वर्षे मे मासस्य 7 दिनाङ्के भारतेन सिन्दूराभियानं समारब्धम् आसीत्, यस्मिन् च पाकिस्तान देशस्य नवसंख्याकानि आतङ्किस्थात्राणि वायवीयाक्रमणद्वारा नष्टीकृतानि आसन्। एतस्मिन् हि आक्रमणे न्यूनातिन्यूनं 100 आतङ्किनः व्यापादिताः आसन्। एतच्च आक्रमणं पहलगाम इत्यत्र पर्यटकानां हत्याक्रमस्य प्रतीकाररूपम् अवर्तत। पाकिस्तान प्रायोजितार्थम् आतङ्क्याक्रमणार्थं कठोरम् उत्तरमासीत् सिन्दूराभियानम्। वर्षपूर्त्यवसरे नवदिल्ल्यां भारतीयसेनायाः DGMO इत्येतस्य पक्षतया पत्रकारवार्ता समायोजितं गता। तत्र लेफ्टिनेंट जनरल राजीव घई इत्यसौ पत्रकारवार्तां सम्बोधितवान्। असौ उक्तवान् यत् सिन्दूराभियानम् एकं संयुक्तं त्रिसेनायुतम् अभियानमासीत्, यस्मिन् स्थलवायुसमुद्रगतानां क्षमतानाम् अभूतपूर्वः समन्वयः दृष्टिङ्गतः आसीत्। एतेन सहैव लेफ्टिनेंट जनरल राजीव घई इत्यसौ विज्ञापितवान् यत् यदापि भारतस्य समक्षम् आतङ्कवादं विरुध्य युद्धविषयः उपस्थितः भवति तदा भारतस्य जनाः सङ्घटिताः भवन्ति। अस्माकं सन्देशः, लक्ष्यं, कार्यं च स्पष्टमस्ति। वयं सिन्दूराभियानद्वारा तत् प्रदर्शनमपि कृतवन्तः। सिर्फ हंगामा खड़ा करना मेरा मकसद नहीं। सिर्फ हंगामा खड़ा करना मेरा मकसद नहीं। मेरी कोशिश है कि ये सूरत बदलनी चाहिए। India's fight against terror, ladies and gentlemen, will go on. A year on, we remember not just the operation, but also the principle behind it. India will defend its sovereignty, its security, its people, decisively, professionally, and with the utmost responsibility. अपरत्र तमिलनाडुराज्ये अपि नवप्रशासनस्य सङ्घटनमभिलक्ष्य सन्देहस्थितिः यथावस्थम् अस्ति। तमिलनाडु विधानसभा निर्वाचने न केनापि दलेन स्पष्टं बहुमतं प्राप्तम्। तावत् अभिनेतुः राजनेतुः विजयस्य TVK इत्येतत् दलं बृहत्तमं दलं संवृत्तमस्ति तत्र। अतः विजयः प्रशासनसङ्घटनप्रयासे संलग्नः अस्ति। यद्यपि राज्यपालः विजयः कथितवान् यत् असौ पूर्वं तु सदने पर्याप्तं समर्थनं प्रदर्शयेत्। अत्रान्तरे चर्चा अस्ति यत् पलानीसामी नेतृत्वे AIADMK इत्येतत् दलं प्रशासनसङ्घटनार्थं प्रयत्नं कर्तुं शक्नोति। तावत् राजनीतिक अनिश्चितता मध्ये स्टालिन् इत्येषः निजविधायकान् मे मासस्य 10 दिनाङ्कं यावत् चेन्नई नगरे अवस्थातुं निर्दिष्टवान्। सम्राट चौधरी रूपेण प्रथमवारं भाजपादलीयः कश्चन नेता बिहारराज्ये मुख्यमन्त्री संवृत्तः। तत्रापि च सम्राट चौधरी इत्येतस्य मन्त्रिमण्डलस्य विस्तारः ह्यः अभवत्। पटना नगरस्थिते ऐतिहासिके गान्धी मैदान इत्यत्र एषः समारोहः आयोजितं गतः। बिहारराज्यस्य मन्त्रिणां शपथग्रहणकार्यक्रमे प्रधानमन्त्री नरेन्द्र मोदी सम्मिलितः अभवत्। अत्रावसरे गृहमन्त्री अमितशाहः, भाजपादलस्य राष्ट्रीयाध्यक्षः नितिन नवीनः, केन्द्रीयमन्त्री JP नड्डाः, पूर्वमुख्यमन्त्री नीतीशकुमारः च मञ्चे समुपस्थिताः आसन्। सम्राट चौधरी इत्येतस्य मन्त्रिमण्डले 32 सदस्याः शपथवचनं स्वीकृतवन्तः। एतेषु भाजपा पक्षतया 15, JDU दलस्य 13, LJPP इत्याख्यस्य दलस्य 2, हिन्दुस्तानी आवाम मोर्चातः 1, RLM दलस्य चापि 1 नेता मन्त्रित्वेन शपथं गृहीतवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः अधुना सूरिनाम, त्रिनिदाद एवं टोबैगो इत्यनयोः देशयोः यात्रायाम् अस्ति। विदेशमन्त्री सूरिनाम देशस्य राष्ट्रीय संसदः अध्यक्षं माइकल अश्विन अधिन इत्येतेन मिलितवान्। उपवेशने नेतॄणां मिथः भारत सूरिनाम सहयोगं, संसदीयम् आदानप्रदानं च दृढं कर्तुं सार्थकचर्चा जाता। विदेशमन्त्री सूरिनाम देशस्य विकासयात्रायां सहयोगं कर्तुम् आश्वासनं प्रदत्तवान्। डॉक्टर एस जयशंकरः उक्तवान् यत् भारत सूरिनाम देशस्य विकासक्षमताः अभिजानाति अथ
तस्य प्रगतियात्रायां भारतदेशः विश्वासयोग्यः सहयात्री सहभागी च भविष्यति इति। राजधान्याः दिल्ल्याः विधानसभा परिसरे अनतिचिरम् एव प्रख्यातस्य कवेः वक्तुः च कुमारविश्वासस्य विशेषप्रस्तुतिः अभवत्, यस्य च विषयः आसीत् अपने अपने राम इति। एतस्मिन् कार्यक्रमे दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्यसौ, दिल्ली विधानसभाध्यक्षः विजेन्द्र गुप्ता इत्यसौ, अन्ये च नैके गणमान्याः उपस्थिताः आसन्। कुमारविश्वासेन तत्र श्रीरामस्य विभिन्नरूपाणि तदीयमूल्यानि च प्रस्तुतानि इति। राम राज्य एक अच्छे राज्य की धारणा का विश्व में मानक है और ये भारत के लोकतंत्र के लिए पूज्य गांधी जी ने पहली बार कहा था। तो इसलिए जहाँ जहाँ विधान बनते हैं, विधानसभाएं, लोकसभाएं, वहाँ राम की मर्यादा, उनकी राज्य व्यवस्था, उनकी नीति, उनका कर व्यवस्था, उनके जगत के कल्याण के विषय में योजनाएं, इन सब के विषय में चर्चा होनी आवश्यक है। ईरान संयुक्त राज्य अमेरिका देशयोः मध्ये पुनः अपि संघर्षः समारब्धः। युद्धविरामस्य अनन्तरम् अपि देशयोः मध्ये गम्भीरः सैन्यसंघर्षः दृष्टिं गतः। ईरान देशेन कथितं यत् संयुक्त राज्य अमेरिका देशेन स्ट्रेट ऑफ होर्मुज़ इत्यत्र प्रवेशोन्मुखं पोतद्वयम् आलक्षितम्, अथ ईरान क्षेत्रे आक्रमणं कृतम्। प्रत्युत्तरे ईरान देशेन अपि होर्मुज़ स्ट्रेट इत्येतस्य पूर्ववर्ति क्षेत्रे अथ चाबहार पोतस्थलस्य दक्षिणवर्ति स्थले स्थितेषु संयुक्त राज्य अमेरिकायाः सैन्यपोतेषु आक्रमणं कृतमस्ति। तावदत्र प्रकरणे संयुक्त राज्य अमेरिका देशस्य सेनया कथितमस्ति यत् होर्मुज़ स्ट्रेट इत्यत्र संयुक्त राज्य अमेरिकायाः डिस्ट्रॉयर इत्येतस्मिन् आक्रमणस्य प्रत्युत्तरे कृतं गतम् एतद् कार्याचरणम्। रूस यूक्रेन मध्ये द्विदिनात्मकः युद्धविरामः प्रवर्तितः अस्ति। विक्ट्री डे इत्येतस्मै समारोहाय रूस देशेन घोषणा कृता आसीत्। एतस्मिन् सन्दर्भे रूस देशेन कथितं यत् यदि संघर्षविरामोल्लङ्घनं भविष्यति तर्हि इतः अपि समुचितं प्रत्युत्तरं प्रदास्यामः इति। तत्र क्रीडावार्तायां तीरन्दाजी विश्वकप इत्याख्यायां लक्ष्यवेधप्रतियोगितायां भारतीय महिला क्रीडिकानाम् अद्भुतं प्रदर्शनम् अवलोक्यमानम् अस्ति। दशमवारं प्रतियोगितां विजितवत् कोरियादलं पराजित्य प्रतियोगितायाः निर्णायके चक्रे भारतेन स्थानं तत्र समर्जितमस्ति। सम्प्रति च स्वर्णपदकार्जनस्पर्धायां चीनदेशेन समं भारतीयक्रीडिकानां साम्मुख्यं भविष्यति इति अवधेयम्। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।